सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ तृतीयोऽध्यायः। सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा घातहस्तिनपुरं तया वाप्तविवित्सितः यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः। तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृता गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः ज्ञातय ससुता स्त्रियः प्रत्युत जग्मुः प्रहर्षेण प्राणं तन्वयिवागतम् अभिसंगम्य विधिवत् परेष्मङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघं विरहौत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासनपरिग्रहं तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वतां। युधिष्ठिर उवाच अपि स्मरत नो युष्मते पक्षच्छाया समेधितान् विपद्घनात् विषाज्ञातेः मोचिता यत्समातृकाः कया वृत्त्यावर्तितं वः शरद्भिः क्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विदा भागवताः तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्तेन गदाभृता अपि न सुहृदस्तात बान्धवाः कृष्णदेवताः दृष्टाश्रुता वा यदवः स्वपुर्यां सुखमासते युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं न त्वप्रियं दुर्विषहं नृणां स्वयम् उपस्थितं नावेदयत् स करुणो दुःखितान् द्रष्टुम् अक्षमः। कञ्चित् कालमतावात्सीत् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अभिप्रधर्यमादण्डं यतावदगकारिषु यावद्ददार शूद्रत्वं शापात् वर्षशतं यमः। युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्दरं भ्रातृभिर्लोकपालाभैः मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामतविज्ञातः कालः परमदुस्तरः। विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम् प्रतिक्रिया नयस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहम् उपाससे अहो महीयसी जन्तोः जीविताशायया भवान् भीमापवर्जितं पिण्डम् आधत्ते गृहपालवते अग्निर्निसृष्टो दत्तश्च गरोधाराश्च दूषिताः हृतं क्षेत्रं धनं येषां
तद्धत्तैरसुभिः कियते तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वाससीव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यस्वखात् परतो वेह जातनिर्वेदात्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत स नरोत्तमः अतो दीचिं दिशं यातो स्वैरज्ञातगतिर्भवान् इतोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधिता जमीडः चित्वा स्वेषु स्नेहपाशान्द्रडिम्नो निश्चक्राम भ्रातृसन्दर्शिताद्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनाम् इव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हुताग्निः विप्रान्नत्वा तिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौभलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावल्घने क्व नस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः सुहृते अपि मय्यकृतप्रज्ञे हतबन्धुः स भार्यया आशंसमानशमलं गङ्गायां दुःखितोपतते पितर्युपरते पाण्डो सर्वान् सुहृदः शिशून् अरक्षतां व्यसनतः पितृव्यौ क्व गतावितः सूतो उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरम् अचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रुणि पाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे प्रभोः पादावनुस्मरन् सञ्जय उवाच नाहं वेद व्यवसितं पित्रोर्वः कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेद गतिं पित्रोः भगवन् क्व गतावितः अम्बा वा हतपुत्रार्ता क्व गता च तपस्विनी कर्णधारयिवा पारे भगवान् पारदर्शकः अता बभाषे भगवान् नारदो मुनिसत्तमः नारद उवाच मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः सपालायस्येमे वहन्ति बलिं ईशितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोताः दन्त्यां बद्धा स्वधामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिं ईशितुः यथा क्रीडोपस्कराणां संयोगविकमाविह इच्छया क्रीडितु स्यातां तथैवेशेच्छया नृणाम् यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ति स्नेहाधन्यत्र मोहजात् तस्मात् जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः
कथं त्वनाथा कृपणा वर्तिरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपधानि चतुष्पदां पल्गूनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन् एकात्मात्मनां स्वदृक् अन्तरो अनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपो अवतीर्णोऽस्याम् अभावाय सुरद्विषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद् यूयमवेक्षध्वं भवेद्यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषीणामाश्रमं गतः श्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नाद्वानुसवनं तस्मिन् हूत्वा चाग्नीं यथाविधि अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वासः प्रत्याहृत षडिन्द्रियः हरिभावनया ध्वस्त रजसत्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्को निरुद्धकरणाशयः निवर्तिता किलाहार आस्तिते स्थाणुरिवाचलः तस्यानन्तरायो मयि वा भूः सन्न्यस्ता किल कर्मणः स वा अत्यतनाद्राजन् परतः पञ्चमेहनी कळेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमाने अग्निभिर्देहे पत्युः पत्नी सहोटजे बहिस्थिता पतिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकयुतस्तस्माद् गन्तातीर्थनिषेवकः इत्युक्त्वा तारुहत्स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहात् चुचः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।